जय श्रीराम। ददौ सा वायुपुत्राय तं हारमसि ते क्षणा हनुमांस्तेन हारेण शुशुभे वानरर्षभः चन्द्रांशुय च गौरेण श्वेताभ्रेण यथाचलः ददौ सा वायुपुत्राय तं हारमसि ते क्षणा हनुमांस्तेन हारेण शुशुभे वानरर्षभः चन्द्रांशुय च गौरेण श्वेताभ्रेण यथाचलः ददौ सा वायुपुत्राय तं हारमसि ते क्षणा हनुमांस्तेन हारेण शुशुभे वानरर्षभः चन्द्रांशुय च गौरेण श्वेताभ्रेण यथाचलः ततो द्विविधमैन्दाभ्यां नीलाया च परं तपः सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः ततो द्विविधमैन्दाभ्यां नीलाया च परं तपः सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः ततो द्विविधमैन्दाभ्यां नीलाया च परं तपः सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः सर्ववानरवृद्धाश्च ये चान्ये वासोभिर्भूषणैश्चैव यथार्हं प्रतिपूजिताः सर्ववानरवृद्धाश्च ये चान्ये वानरेश्वराः वासोभिर्भूषणैश्चैव यथार्हं प्रतिपूजिताः सर्ववानरवृद्धाश्च ये चान्ये वानरेश्वराः वासोभिर्भूषणैश्चैव यथार्हं प्रतिपूजिताः विभीषणोऽथ सुग्रीवो हनुमान् जाम्बवांस्तथा सर्ववानरमुख्याश्च रामेणाक्लिष्टकर्मणा विभीषणोऽथ सुग्रीवो हनुमान् जाम्बवांस्तथा सर्ववानरमुख्याश्च रामेणाक्लिष्टकर्मणा विभीषणोऽथ सुग्रीवो हनुमान् जाम्बवांस्तथा सर्ववानरमुख्याश्च रामेणाक्लिष्टकर्मणा यथार्हं पूजिताः सर्वैः कामै रत्नैश्च पुष्कलैः प्रहृष्टमनसः सर्वे जग्मुरेवा यथागतम् यथार्हं पूजिताः सर्वैः कामैरत्नैश्च पुष्कलैः प्रहृष्टमनसः सर्वे जग्मुरेवा यथागतम् यथार्हं पूजिताः सर्वैः कामैरत्नैश्च पुष्कलैः प्रहृष्टमनसः सर्वे जग्मुरेव यथागतम्